ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ चे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः अनुपग्रहपराय नमः ॐ वृद्धये नमः ॐ अनघायै नमः ॐ हरिवल्लभाय नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणाय नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियाय नमः ॐ पद्महस्ताय नमः ॐ पद्माक्षै नमः पद्मसुन्दर्यै नमः पद्मोद्भवाय नमः ॐ पद्ममुपयै नमः ॐ पद्मनाभवप्रियायै नमः ॐ जनन्ये नमः ॐ पुष्टये नमः ॐ दिद्रनाशिन्ये नमः ॐ प्रीतिपुष्करिण्ये नमः सुन्धरायै नमः उदाराङ्गाय नमः हरिण्ये नमः ॐ हेममालिन्य